ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्ते बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमस्तुतम् आविर्भूतं च शिक्षातु प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं च योगी योगिनां वरः। नमो गणपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ये ततसर्वतीर्जयोदीते सब्रह्मभूयाय कल्पते स सर्वत्र सुखमेतते स सर्वविघ्नेन बाध्यते स पञ्चमहापादपावपादकात्रमुच्यते सायमधीयानो दिवसकृतं पापन्नाशयति प्रातरधीयानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्चानः पापो पापो भवति सर्वत्राधीयानो पवित्नो भवति धर्ममर्थं कामं मोक्षं च विन्दति इत्थमधर्मतीर्थमधिष्ठाय न देयं यो यदि मोहान्नाश्रितपापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तं अनेनानुसाधयेत् अनेन गणपतिमभिषिञ्चति सवाग्नी भवति।